राधा ज्ञान राधा ज्ञानी मरक्काथा राधा राधा ज्ञान राधा कण्णनी मरक्का राधा बृन्दा രാധ മറന്നിട്ടും മറക്കാത്ത രാധ രാധേ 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 മറന്നിട്ട് മറക്കാത്ത രാധ മറന്നിട്ട് മറക്കാത്ത രാധ रिक्षाकर राधाकवचं श्रीपार्वत्युवाच कैलासवासिन् भगवन् भक्तानुग्रहकारक राधिकाकवचं पुण्यं कथयस्व मम प्रभो यद्यस्ति करुणानाथ त्राहि मां दुःखतोभया त्वमेव शरणं नाधा शूलपाणि पिनागद्र श्रीमहादेव उवाच शृणुष्व गिरिजे तुभ्यं कवचं पूर्वसूचितं सर्वक्षाकरं पुण्यं सर्वहत्याहरं परं हरिभक्तिप्रदं साक्षाद्भक्तिमुक्तिप्रसाधनं त्रैलोक्याकर्षणं देवी हरिसान्निध्यकारकं सर्वत्र जयदं देवी सर्वशत्रुभयावहं सर्वेषां चैव भूतानां मनोवृत्तिकरं परं चतुर्धा मुक्तिजनकं सदानन्दकरं परम् यज्ञानां फलदायकम् इदं कवचमज्ञात्वा राधामन्त्रं च योजपेत् सानाप्नोतिफलं तस्य विघ्नदस्य पदे पदे ऋषिरस्य महादेवो अनुष्ठुप्छन्दश्च कीर्तिता राधास्य देवता प्रोक्ता राम् बीजं कीलकं स्मृतं धर्मार्थकाममोक्षेषु विनियोगप्रकीर्तिता श्रीराधासे शिरःपादु ललाटं राधिका तथा नेत्रयुगलं कर्णौ गोपीन्द्रनन्दिनी हरिप्रिया नासिकां च भ्रूयुगं शशिशोभना ओष्ठं पादु कृपादेवी अधरं गोपिका तथा वृषभानुसुतादन्दान् चिपुकं गोपनन्दिनी चन्द्रावली पादु गण्ठं जिह्वां कृष्णप्रिया तथा कण्ठं पादु हरिप्राणा बाहुद्वौ चन्द्रवदना उदरं सुबलस्वसा कोटियोगान्विदा पादौ पादौ नखान् नखाञ्च्रमुखी पादौ गुल्फौ गोपालवल्लभा नखान् विदुमुखी दे गोपीपादतलं तथा शुभप्रदापादु पृष्ठं कक्षा श्रीकान्तवल्लभा जानुदेशं जया पादु हरिणी पादु सर्वदा वाक्यं वाणी सदा पादु धनागा कृष्णरदा कृष्णप्राणा च पश्चिमा उत्तरां हरिदा पादु दक्षिणां वृषभानुजा नैशमेव दिवाक्ष्वेटितमेखला सौभाग्यदा मध्यदिने सायाह्ने कामरूपिणी रौद्री प्रातपादु मां हि नो रजनेक्षये हे तु केतुमालादिवार्थके शेषापराह्नसमये शमिदा सर्वसन्धिषु योगिनी भोगसमये रदौ सदा कामीशी कौतुके नित्यम् सर्वदा सर्वकार्येषु राधिका कृष्णमानसा इत्येतत् कथितं देवि कवचं परमा सर्वरक्षाकरं नाम र्थसिद्धिस्तस्य स्यात् यद्यन्मनसि वर्तते राजद्वारे सभायां च सङ्ग्रामे शत्रुसङ्कटे प्राणार्थनाशसमये यः पठेत्प्रयतो नर तस्य सिद्धिर्भवेदेवी न भयं विद्यते क्वचित् आराधिका च तेन सत्यं न संशया गङ्गास्नाधरेर्नाम ग्रहणाद्यत् फलं लभे तत्फलं तस्य भवतीय पठेत्प्रयदशुचि हरिद्रा चन्द्रमण्डितं हरिचन्दनं कृत्वा लिखित्वा भूर्जे च धारयेत् मस्तके भुजे कण्ठावा देवदेवेशि सा हरिर्नात्र संशय कवचस्य प्रसादेन ब्रह्मा सृष्टिं स्थितिं हरि संहारं चाहं नियतं करो वि वैष्णवाय विशुद्धाय विरागगुणशालिनी दद्यात् कवचमव्युग्रमन्यथा नाशमाप्नुया